मंगलाचारयुक्तानां नित्यं च प्रयतात्मनां जपतां जुह्वतां चैव विनिपातो न विद्यते। मंगलद्रव्याचारयुक्तानां नित्यं प्रयतात्मनां भवतां समेषामपि समीक्षकाणां सादरं स्वागतं समाचर्यमाणा पुनरपि नवम अंकमादाय उपस्थिता एषा अहमस्मि लता। जपताम् अथ जुह्वतां पवित्रात्मनां सुधी जनानां भवताम् अत्र अहं गवीश द्विवेदी अपि अभिनंदन पुरस्सरम् अभिवंदनं करोमि। गवीश श्लोकमेकं स्मरामि। संकल्पात् जायते कामः सेव्यमानो विवर्धते। यदा प्राज्ञो विरमते तदा सद्यः प्रणश्यति। आम दर्शकाः, श्लोकानुसारम् अस्माकं सर्वाः कामनाः संकल्पादेव जायन्ते। कामानां यावत् सेवनं क्रियते तावदेव वर्धन्ते एताः। समीक्षकाः, कश्चन बुद्धिमान् कामेभ्यः विरक्तिम् अनुभवति चेत् झटिति एव एताः नष्टाः अपि भवन्ति इत्यस्ति श्लोके उपदिष्टं विशिष्टम्। बहु सम्यक्। अद्यतनं कार्यक्रमारम्भकं सुभाषितमपि कामजनितं विषयमेव ख्यापयति। कामं कामयमानस्य यदा कामः समृद्ध्यते अथैनमपरः कामस्तृष्णा विद्यते बाणवत्। मनुष्य की जब एक कामना पूर्ण हो जाती है तो उसकी दूसरी कामना भी जाग उठती है। कहा भी गया है, तृष्णा अर्थात इच्छाएं या इच्छाओं की प्यास बाण के समान तीक्ष्ण प्रहार करती हैं। When one wish of a person is fulfilled, another wish arises. It is said, Trishna, that is desires or the thirst for desires, strikes as sharply as an arrow. भोगान भुक्ता वयमेव भुक्ताः, तपो न तप्तं वयमेव तप्ताः। कालो न यातो वयमेव याताः, तृष्णा न जीर्णा वयमेव जीर्णाः। तृष्णायाः नैव अस्ति अन्तः, अतः यथावश्यकम् एतन्नियन्त्रणम् उपदिशति सुभाषितम्। अस्तु, कार्यक्रमे अग्रे सरामः। दर्शकाः, चलायमाने इह संसारे सर्वे अपि सन्ति सन्ततं सञ्चलन्तः। अथ अस्माकम् अग्रिमः प्रवाहि वार्ता प्रभागः सञ्चलनशीले इह संसारे नक्तं दिवं समाचर्यमाणान् घटनाक्रमान् एव संकलय्य प्रस्तौति। प्रधानमंत्री नरेंद्र मोदी केरल राज्यस्य वायनाड स्थलं सम्प्राप्तवान्। तत्रसौ भूस्खलनेन दुष्प्रभावितानां क्षेत्राणां वायवीयं सर्वेक्षणं च कृतवान्। सममेव सहायता पुनर्वास कार्याणां निरीक्षणमपि कृतवान् प्रधानमन्त्री। राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या रविवासरे फिजी, न्यूजीलैंड, तिमोर लेस्ते देशानां 6 दिवसीय यात्राक्रमे न्यूजीलैंड देशस्य सफलयात्रां सम्पाद्य तिमोर लेस्ते इति देशस्य राजधानीं दिल्लीं प्राप्तवती। वक्फ बोर्ड इति संशोधन विधेयकम् अवलम्ब्य संसदः 31 संसदीय संयुक्त समितेः संघटनं सञ्जातमस्ति। समित्यां 21 लोकसभायाः अथ 10 राज्यसभायाः सदस्याः सम्मिलिताः सन्ति। संसदः सदनद्वयम् अनिश्चितकालाय स्थगितम्। सममेव अर्थसङ्कल्पसत्रस्य अपि समापनं सञ्जातम्। संसदीय कार्यमन्त्री किरेन रिजिजूः इत्येषः उक्तवान्, अत्यन्तम् उपयोगित्वेन आसीत् अर्थसङ्कल्पसत्रमेतत्। सम्पूर्णेऽपि देशे हर घर तिरंगा इति प्रतिगृहं त्रिवर्णध्वजः इत्येतदभियानम् अगस्ट मासस्य 9 दिनाङ्कतः समारब्धम्। एतस्य मासस्य एव 15 दिनाङ्कं यावत् आचर्यमाणे एतस्मिन् अभियानावधौ प्रधानमन्त्री नरेंद्र मोदी जनान् समाहूतवान् यत् ते त्रिवर्णध्वजेन सह स्वाकृष्ट छायाचित्राणि प्रकाशयन्तु इति। बांग्लादेशे प्रचंड विरोध प्रदर्शनात् परम् अनेकेषु भागेषु हिंसायाः घटनाः दुरापन्नाः। तत्र हि शासन परिवर्तन स्थितिवशात् प्रधानमन्त्री पदासीना शेख हसीना इत्यसौ अपि त्यागपत्रं प्रदाय देशं त्यक्तवती। तत्रत्येन राष्ट्रपतिना संसदः विघटनं विधाय नोबेल पुरस्कार विजेतुः मोहम्मद यूनुस इत्यस्य नेतृत्वे प्रशासनं संघटितमस्ति। ब्राजील देशस्थे साओ पाउलो इत्यत्र सञ्जाता विमान दुर्घटना। विमानचालकदलं समेत्य समेऽपि 61 यात्रिणः मृत्युम् उपगताः।
पेरिस ओलम्पिक इत्येतस्यां प्रतियोगितायां भारताय लक्ष्यवेधक्रीडिका मनुभाकरः पदकद्वयं, नीरज चोपड़ाः इत्येषः च अर्जितवान् प्रथमं रजतपदकम्। हॉकी क्रीडायामपि भारतीयेन पुरुषदलेन भद्रतरप्रदर्शनं पुरस्सरं कांस्यपदकं जितम्। सहैव भारतीयः मल्लक्रीडकः अमन सहरावतः इत्येषः अपि स्वीये प्रथमे एव ओलम्पिक पदार्पणे कांस्यपदकम् अर्जितवान्। राष्ट्रपतिना प्रधानमन्त्रिणा च सर्वेऽपि वर्धापिताः। सुधीयः संस्कृतिप्रियाः दर्शकाः, प्रवाहिवार्तानाम् अनन्तरम् आयान्तु साम्प्रतं संस्कृतसंस्कृत्योः संरक्षणार्थं विशिष्टप्रकल्पविषये जानीमः एतेन वृत्तविशेषमाध्यमेन। तीर्थराजे प्रयागराजे राजते संस्कृतप्रसारकः ऐतिहासिकः परिसरविशेषः। गङ्गानाथझा परिसरनाम्ना संस्कृतसंस्थानेषु अतीव माहात्म्यं सन्धत्ते एषः। केन्द्रीयसंस्कृतविश्वविद्यालयस्य अन्यतमः ऐतिहासिकः परिसरः एषः विशेषतः संस्कृतशोधार्थं परिकीर्त्यते स्म, परिकीर्त्यते च। स्वनामधन्यः गङ्गानाथझा परिसरः तु विगतशताब्दीकेन गङ्गानाथझा इत्येतेन प्रथितेन विद्वद्वरेण्येन हि समाख्यायते। वो इतने प्रतिभाशाली थे कि जब वो अध्ययन कर रहे थे उसी समय अध्ययन काल में ही उन्होंने संस्कृत के 3 अत्यंत प्रौढ़ ग्रंथों का आंग्ल अनुवाद किया। उन्हीं की स्मृति में इस संस्थान का निर्माण उनके शुभेच्छुओं और उनके शिष्यों और उनके पारिवारिक सदस्यों द्वारा की गई। संस्कृत क्षेत्रीयान् साधारण समेत्य अन्येषां विशेष पाठ्यक्रमादीनां कारणादपि अधुना परिसरः एषः अद्वितीयत्वं सन्धत्ते। भारतीय ज्ञान परंपरा में और अंतःशास्त्रीय बहुशास्त्रीय अनुसंधान हेतु तथा प्रयोगात्मक अनुप्रयोगात्मक अनुसंधान हेतु प्रोत्साहन किया जा रहा है। संस्कृत जगत में एक नई आशा, नया विश्वास उत्पन्न हो रहा है और शोध छात्र इस दिशा में शोध कार्य कर रहे हैं। विशेषतः एतस्मात् सत्रादेव अत्र IKS इत्यस्य अर्थात् भारतीय ज्ञान परंपरायाः पाठ्यक्रम विशेषस्य अध्ययनम् अध्यापनं च प्रवर्तमानमस्ति। वर्तमान में हमारे विश्वविद्यालय का जो गंगानाथ झा परिसर है उसे भी भारतीय ज्ञान परंपरा केंद्र के रूप में एक केंद्र प्राप्त है। प्रारंभिक स्तर पर हमने भारतीय ज्ञान परंपरा के पाठ्यक्रम में उन विषयों को रखा है जिन विषयों का अवबोध सामान्य कला वर्ग के विद्यार्थी भी कर सकते हैं, जिसके अंतर्गत आयुर्वेद है, अर्थशास्त्र है, समाजशास्त्र है। इसके साथ साथ प्राचीन भारत में ज्ञान विज्ञान की जो परंपरा रही है उसका परिचय है। क्रमशः हम IKS पर आधारित एक अलग से पृथक पाठ्यक्रम भी MA का शुरू करेंगे। उसके अंतर्गत IKS के सामान्य विषयों के साथ IKS के विशेष शाखा में हम स्पेशलाइजेशन कराएंगे। परिसरस्य एतस्य पुस्तकालयः अपि प्राचीनः सन् शोधदृष्ट्या अतिमाहात्म्यं भजते। वस्तुतः संस्कृतजगति सर्वतः समादृताः प्राक्तन्यः बहव्यः पाण्डुलिपयः अत्रत्याः नूनं परिसरवैशिष्ट्यभाजिन्यः। भारतीय ज्ञान परंपरा के मूल स्रोतभूत यह पांडुलिपियाँ हमारे देश के विविध हस्तलेख संग्रहालयों में, मंदिरों में, मठों में और अन्य व्यक्तिगत संग्रहों में संग्रहित हैं और संरक्षित हैं। इन पांडुलिपियों में भारतीय ज्ञान परंपरा निहित है और संरक्षित है। इस दृष्टि से इस विभाग के द्वारा प्रचलित यह पाठ्यक्रम अवश्य उपकारक है। समग्रतः संस्कृतस्य भारतीय संस्कृतेः च अध्ययनाध्यापनार्थम् उत्कृष्टतां भजमानः गङ्गानाथझा परिसरः परिसरान्तरेभ्यः किं वा अन्याभ्यः अपि संस्कृतसंस्थाभ्यः प्रेरणास्वरूपतां समाविश्य स्वस्मिन् संस्कृताकाशे चकास्ति इति निस्संशयम्। नारायणदत्तमिश्र विहितं वार्तावलीवृत्तं DD न्यूज़।
अध्ययनाध्यापनक्रमे विशिष्टस्थानं भजमानस्य अस्य विश्वविद्यालयीय परिसरस्य नूतन पाठ्यक्रमपरः प्रकल्पः एषः स्तुत्यः संस्कृतछात्रैः च समर्चनीयः अस्ति। सम्यक्, एतेन सकलमपि संस्कृतजगत् प्रेरितं भवेत्। आम्, दर्शकाः तावत् अधुना वार्तावल्यां क्रमः समुपस्थितः त्रिज्याप्रभागस्य, यत्र च वयं प्रदर्शयामः संस्कृतेन सुसंस्कृतान् साधितसंवादान्। एतस्मिन् च पर्याये एतदङ्कीयः संवादातिथिः अस्ति व्याकरणशास्त्रनिष्णातः केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रयागराजस्थितस्य गंगानाथ झा परिसरस्य निदेशकः शिक्षावित् च प्रोफेसर ललित कुमार त्रिपाठीवर्यः। आयान्तु प्रयागराजे अस्मत्सहयोगिना दृश्याङ्कितं संवादमेतम् अवलोकयामः। वार्तावल्याम् अहं भवतः हार्दं स्वागतं करोमि। गंगानाथ झा परिसरः यः अस्ति वस्तुतः केन्द्रीय संस्कृत विश्वविद्यालयस्य परिसरेषु विशिष्टः कश्चन परिसरः अस्ति। एतस्य इतिहासानुसारं वैशिष्ट्यम् अथ तत्र शोधादिदृष्ट्या वैशिष्ट्यं यदस्ति तद् वस्तुतः अहं भवद्मुखादेव श्रोतुकामः। नमस्कारः। केन्द्रीय संस्कृत विश्वविद्यालयस्य 13 परिसराः वर्तन्ते। तेषु अन्यतमः अयं परिसरः वर्तते। अयं परिसरः शोधदृष्ट्या वैशिष्ट्यम् आदधाति। अस्य परिसरस्य स्थापना 43-19 वर्षे संजाता। मूलरूपेण अयं परिसरः गंगानाथ झा रिसर्च इन्स्टिट्यूट् इति नाम्ना स्थापितः। अस्य संस्थानस्य स्थापने तात्कालिकानां महतां विदुषाम् आचार्याणाम् अवदानम् आसीत्। तेषु वरिष्ठाः आसन् महामना पंडित मदन मोहन मालवीयाः, सर्वपल्ली डॉक्टर राधाकृष्णन महोदयाः, तात्कालिकाश्च अतीव अग्रगण्याः विद्वांसः, नेतारः, प्रशासकाश्च, अपि च गंगानाथ झा महोदयानां परिवारसदस्याः। एवम् अस्य परिसरस्य स्थापना आसीत्। आरम्भकालतः अयं परिसरः शोधकेन्द्ररूपेण प्रतिष्ठितः आसीत्। प्रारम्भकालतः अस्मात् परिसरात् एका अतीव प्रतिष्ठिता जर्नल ऑफ द गंगानाथ झा रिसर्च इंस्टीट्यूट इति नाम्नी शोधपत्रिका प्रकाश्यमाना आसीत्, अस्ति च इदानीमपि। अपि च अस्मात् परिसरात् हस्तलेखम् आश्रित्य पुनश्च शोधकर्म आश्रित्य बहूनि कार्याणि सञ्जायमानानि आसन्। तानि इदानीमपि अनुवर्तन्ते। तानि अतिरिच्य नूतनाः बहवः उपक्रमाः अस्मिन् परिसरे आरब्धाः वर्तन्ते। वस्तुतः तत्र IKS नाम भारतीयज्ञानपरम्परा नाम अस्ति। तस्य एव अपि पाठ्यक्रमस्य इदानीम् अत्र एव आरम्भः जायमानः अस्ति। तस्मिन् विषये कृपया विशिष्य ज्ञापयतु। यतोहि नाम साधारणी प्रतिपत्तिः भवति यत् नाम ज्ञानपरम्परायामेव तत्र यानि शास्त्राणि इदानीम् अध्याप्यमानानि सन्ति, यथा नाम वेदः, व्याकरणं, साहित्यं वा, तर्हि अत्र IKS नाम्ना यत्किमपि पाठयिष्यते तत्र विशिष्टं किं स्यात्? वस्तुतः अस्मिन् वर्षे अस्माकं परिसरे एकं भारतीयज्ञानपरम्परा केन्द्रं स्थापितम्। अनेन केन्द्रेण अस्माभिः नूतनाः उपक्रमाः सङ्कल्पिताः वर्तन्ते। तेषु प्रथमः एकः उपक्रमः आरब्धः, MA इन् संस्कृत। तत्र IKS इति भारतीयज्ञानपरम्पराम् अपि आश्रित्य विशेषज्ञता क्षेत्रम् अस्माभिः एकम् इतोपि विकल्परूपेण प्रदत्तं वर्तते। पुनः अन्य शाखास्तु वर्तन्ते एव, वेदः, साहित्यं, व्याकरणं, दर्शनम्, एताः विशेषज्ञताशाखाः सन्ति। ताभिः सह भारतीयज्ञानपरम्परा विशेषज्ञताशाखा एका अपरापि स्थापिता वर्तते। आरम्भे MA संस्कृत मध्ये एकः उपक्रमः, एकं विशेषज्ञताक्षेत्रम् अस्ति। अनन्तरं शनैः अस्माभिः डिप्लोमा पाठ्यक्रमाः अपि च IKS विषयम् आदाय MA पाठ्यक्रमः, स्वतन्त्रः पाठ्यक्रमः अपि इदानीं योजनायां वर्तते। तत्रापि अस्माभिः कार्याणि क्रियन्ते। एवम्। अथ IKS इत्येतत् अतिरिच्य अपि नाम सिविल् सर्विसेज् इत्येतदर्थम् अथ नाम विधिविषयमपि अङ्गीकृत्य, आधुनिकविधिविषयम् अङ्गीकृत्य अपि तत्र
नाम पाठ्यक्रमाः नाम आरब्धाः सन्ति अन्येषु परिसरेषु, तर्हि तद्दिशा अपि भवान् तत्र किमपि दर्शकान् तत्र विज्ञापयेत्, तर्हि तेऽपि लाभान्विताः स्युः मन्ये, ते अपि विशिष्य अवगच्छेयुः यत् एतदपि। अवश्यम् अवश्यं। वस्तुतः अस्माकं विश्वविद्यालयः भारतीयज्ञानपरम्पराक्षेत्रे नैकान् पाठ्यक्रमान् आरब्धुम् इच्छति। तस्यां दिशि अत्र एकं केन्द्रं स्थापितम्। एतेन सहैव अस्माकं परिसरेषु अपि एतादृशाः पाठ्यक्रमाः आरब्धाव्याः इति धिया लक्ष्मणपुरी परिसरात् अस्माभिः BA सिविल् सर्विसेस् इति एकः पाठ्यक्रमः, पुनः जयपुरपरिसरात् LLB इति पाठ्यक्रमः आरभ्यते। तत्र LLB इति पाठ्यक्रमे भारतीयज्ञानपरम्पराम् आश्रित्य भारतीया या न्यायप्रणाली आसीत्, भारतीया या सामाजिकी व्यवस्था, नीतिव्यवस्था, दण्डनीतिव्यवस्था, न्यायप्रणाली च आसीत्, तां व्यवस्थामपि आश्रित्य नूतनः यः पाठ्यक्रमः वर्तते विधिक्षेत्रस्य, सोऽपि युक्तः वर्तते। अतः तादृशः एकः अयं नूतनः उपक्रमः वर्तते। एवमेव BA सिविल् सर्विस् इति द्वारा अस्माभिः संस्कृतेन सह भारतीयविद्याः अपि पाठ्यन्ते। अपि च ये अस्यां दिशि गन्तुकामाः युवानः सन्ति, ते अत्र स्नातक अध्ययनक्रमे भारतीयज्ञानपरम्पराम् अपि पठिष्यन्ति। एतेन सह आधुनिकविषयाः ये सन्ति, ते ये सिविल् सेवायाम् अपेक्षिताः, तेषामपि अध्यापनं भविष्यति। अपि च संस्कृतशास्त्रेष्वपि एकं शास्त्रं किमपि आदाय तेषां दक्षता अपि भविष्यति। नैकविधाः उपक्रमाः अस्माभिः अस्माकं विश्वविद्यालयपक्षतः अस्माकं माननीयानां कुलपतिमहोदयानां यः सङ्कल्पः वर्तते, तं सङ्कल्पम् आश्रित्य अस्माभिः उपक्रमाः क्रियमाणाः सन्ति। इदानीम् आरम्भिकः कालः वर्तते, शनैः शनैः अस्यां दिशि प्रगतिः भविष्यति। आचार्य, वस्तुतः केन्द्रीयसंस्कृतविश्वविद्यालयः नाम एवं विधान् उपक्रमान् तत्र नाम आरब्धवान् एव, परन्तु मम प्रश्नः अस्ति यत् कथमिव एतेषां पाठ्यक्रमाणां पाठनं नाम सर्वथा संस्कृतेनैव स्यात्, यतोहि नाम विश्वविद्यालयः संस्कृतस्य अस्ति, साक्षात् संस्कृतस्य, परन्तु यदा नाम सिविल् सर्विसेस् इत्येतदर्थं यदि छात्राः अत्र आगताः भवेयुः, तर्हि तत्र आवश्यकता न भवति सर्वं संस्कृतमेव नाम उत्तरेयुः ते, एवं तथा आवश्यकता न भवति। नाम प्रश्नत्रयं वा नाम 50% 50% नाम स्वभाषायां लिखितुं शक्नुवन्ति ते उत्तराणि, अथ 50% एव नाम संस्कृतेन, तर्हि कथमिव तेषाम् अध्यापनं भवेत्? अस्माकं यत् संस्थानं तद् पारम्परिकपाठ्यक्रमांस्तु चालयत्येव, तत्र माध्यमरूपेण संस्कृतमेव वर्तते। किञ्च एते ये नूतनाः पाठ्यक्रमाः, तत्र अस्माभिः संस्कृतमाध्यमस्य आग्रहः न क्रियते। एवं किञ्च ये छात्राः अत्र पठिष्यन्ति, तेषां संस्कृतज्ञानमपि सम्पादयिष्यते। अपि च BA सिविल् सर्विस् मध्ये ये आगच्छन्ति, तैः संस्कृतविषयः IS परीक्षायां स्वीकर्तुं शक्यः, तर्हि संस्कृतं तैः अध्येतव्यम्। अतः सिविल् सेवायां संस्कृतस्य यादृगध्ययनम् अपेक्षितं, यथा अध्ययनम् अपेक्षितं, तत्र अस्माकं बलं भवति। पुनश्च ये अनिवार्याः विषयाः, आधुनिकाः विषयाः, तत्र ये समाजशास्त्रस्य स्युः, राजनीतिविज्ञानस्य स्युः, भारतीयसंविधानस्य स्युः, अर्थशास्त्रस्य स्युः, अर्थव्यवस्थायाः कृते स्युः, अन्ताराष्ट्रीयसम्बन्धाः स्युः, अपि च तेषां तार्किकी परीक्षा भवेत्, प्राशासनिकी योग्यता भवेत्, गणितीययोग्यता भवेत्, आङ्ग्लयोग्यता भवेत्, सा सर्वापि योग्यता अस्माभिः सम्पादयिष्यते। अस्माकं विश्वविद्यालयस्य अयं सङ्कल्पः। तत्र लक्ष्यं वर्तते संस्कृत अधीयानाः छात्राः अथवा सिविल् सेवायां गन्तुकामाः छात्राः अपि संस्कृतेन सम्बद्धाः स्युः, तर्हि उभयथा अयं पाठ्यक्रमः उपकरिष्यति। ये संस्कृतछात्राः तेपि अत्र प्रवेष्टुम् अर्हन्ति, ये च आधुनिकाः अन्यविधे क्षेत्रे अधीयानाः वर्तन्ते, ते अत्र आगत्य संस्कृतविषयम् अधीत्य अस्माकं विश्वविद्यालयद्वारा अस्यां दिशि ते गन्तुं प्रभवन्ति। अपि च माध्यमस्य तत्र आग्रहः नास्ति, केवलं संस्कृतविषयाः यावन्तः ते यावत् संस्कृतं तैः ज्ञातव्यं, तावत् संस्कृतं तेषां कृते बोध्यते। एवमेव अस्माभिरपि अत्र MA पाठ्यक्रमः यः सञ्चाल्यते, तत्रापि तथा आग्रहः नास्ति। यथा MA पाठ्यक्रमः अन्यत्र वर्तते, तथा माध्यमरूपेण अत्रापि किञ्चित् अधिकम् अस्माभिः न आरोप्यते।
अतः किञ्चित् न्यूनतमं तु संस्कृतम् अस्माभिः पाठ्यते, ते तु पठिष्यन्ति, योग्यता तु तेषां सम्पादयिष्यते। एवमेव ला मध्येपि यः पाठ्यक्रमः तत्रापि संस्कृतविषयाः ये सन्ति केचन धर्मशास्त्रीयाः ग्रन्थाः, स्मृतिविषयाः, तेषां किञ्चित् अध्ययनार्थं योग्यता सम्पादनीया संस्कृतस्य, किञ्च सम्पूर्णस्य पाठ्यक्रमस्य माध्यमं संस्कृतं भवति इति नास्ति, विकल्पः वर्तते। आङ्ग्लमपि अस्ति, हिन्दी अपि अस्ति। इदानीं भारतीयभाषाः अपि प्रोत्साहनीयाः। शनैः शनैः अस्माभिः सर्वत्र पाठ्यक्रमः कर्तुम् अवसरः यथा भवेत् तथा कल्पयिष्यते, किञ्च इदानीं तु भाषात्रयं वर्तते, संस्कृतम्, आङ्ग्लं, हिन्दी, अपि च संस्कृतस्य पूर्णतया माध्यमम् अनिवार्यं नास्ति। बहुशः धन्यवादः आचार्य। भवता तत्र विशिष्य वार्तावली साक्षात्कारार्थं समयः कल्पितः, एतदर्थम् अहं वार्तावलीपक्षतः विशिष्य पुनरपि धन्यवाद वचांसि प्रकटयामि। नमस्करोमि च अत्र भवन्तं पुनरपि। नमस्कारः। तृतीयप्रभागीयः संस्कृतसंवादः एषः अवश्यं भवतां दर्शकानां कृते अपि ज्ञानवर्धकः सिद्धः स्यात्। नूनमेव संस्कृतज्ञानगङ्गाम् अवगाह्य अधुना कार्यक्रमे समयः अस्ति सङ्गीतगङ्गायाम् अवगाहनस्य। एतदर्थं च संस्कृतसङ्गीतनिर्झरी प्रभागे आस्वादयामः संस्कृतनिष्ठां प्रस्तुतिम् एताम्। प्रभुं प्राणनाथं विभुं विश्वनाथं जगन्नाथनाथं सदानन्दभाजाम् भवद्भव्यभूतेश्वरं भूतनाथं शिवं शङ्करं शम्भुमीशानमीडे। गले रुण्डमालं तनो सर्पजालं महाकालकालं गणेशादिपालं जटाजूटगङ्गोत्तरङ्गैर्विशालं शिवं शङ्करं शम्भुमीशानमीडे। मुदामाकरं मण्डनं मण्डयन्तं महामण्डलं भस्मभूषाधरं तम् अनादिं ह्यपारं महामोहमारं शिवं शङ्करं शम्भुमीशानमीडे। सुमधुरायाः संस्कृतसङ्गीतप्रस्तुतेः अनन्तरम् अधुना क्रमः आसन्नः कार्यक्रमावसानस्य। एतत् क्रमे एव पौनःपुन्येन निवेद्यन्ते भवन्तः यत् स्वीयप्रतिक्रियाः परामर्शाः वा अस्मभ्यम् अवश्यं प्रेषयन्तु। स्वीयकथ्यं पथ्यं वा प्रेषयितुम् अधोलिखितानि सङ्केतस्थलानि समाश्रयन्तु इति। संस्कृतेन संस्कृतसंवर्धनाय राष्ट्राभिमानवर्धनाय च कार्यरताः सन्तः भारतीयभाषासु अन्यतमायां संस्कृतभाषायां रमन्ताम् अस्माश्च अनुज्ञापयन्तु अग्रिमाङ्कसज्जतायै। भवतु तावत् शुभं शिवं मङ्गलं च। नमो नमः। स्वयं यः प्रभाते नरशूलपाणि पठे स्तोत्ररत्नं द्विह प्राप्य रत्नं सुपुत्रं सुधान्यं सुमित्रं कलत्रं विचित्रै समाराध्य मोक्षं प्रयाति। प्रभुं प्राणनाथं विभुं विश्वनाथं जगन्नाथनाथं सदानन्दभाजाम् भवद्भव्यभूतेश्वरं भूतनाथं शिवं शङ्करं